शतानन्दः शतधृतिः विरिञ्चो अजो विरिञ्चनः विष्णुर्नारायणः कृष्णः वैकुण्ठो विष्टरश्रवाः दामोदरो हृषीकेशः केशवो माधवः स्वभूः दैत्यारिः पुण्डरीकाक्षः गोविन्दो गरुडध्वजः पीताम्बरो च्युतशार्ङ्गे विश्वक्सेनो जनार्दनः उपेन्द्र इन्द्रावरजः चक्रपाणिश्चतुर्भुजः पद्मनाभो मधुरिपुः वसुदेवस्त्रिविक्रमः देवकीनन्दनः शौरिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरधोक्षजः विश्वम्भरः कैटभजित् विधुश्रीवत्सलाञ्छनः गदाग्रजो मुञ्जिकेशो दाशार्हो दशरूपभृत् वसुदेवोऽस्य जनकः स एवानकदुन्दुभिः बलभद्रः प्रलम्भघ्नो बलदेवोऽच्युताग्रजः रेवतीरमणो रामः कामपालो हलायुधः नीलाम्बरो रौहिणेय तालाङ्को मुसलीहलीं संरक्षणशीरपाणिः काळिन्दी भेदनो बलः मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पकोन्नङ्गः कामः पञ्चशरस्मरः शम्बरारिर्मनसिजः कुसुमेषुरनन्यजः पुष्पधन्वा रतिपतिः मकरध्वज आत्मभूः शृङ्गारयोनिः श्रीपुत्रः शूर्पकारातिरित्यपि अरविन्दम् अशोकं च च्यूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः